Chapter 15 Namo Maharshaya Nityam. Introduction. There were many social reformers in the 19th century. On the one hand, there are such reformers who, with an understanding, that is, insight, that they developed through foreign education, launched a movement to eradicate the social evil customs and bad practices that were prevalent in the society at that time and tried to bring out social reforms politically through enactments. On the other hand, there were such social reformers as, through the understanding developed in them by taking national and ancient Indian education, launched a movement to totally eradicate evil social practices and custom and did not attempt to pass enactment politically. But they tried to bring about social reforms by developing social awareness in people. Amongst these social reformers, Maharshi Dayananda tops the list. Maharshi Dayananda, by bringing about thinking revolution, tried to break the feeling of high and low in people in helping women get the position of respect in the society and in eradicating different pretenses that were prevalent in the society in the name of religion, did a stupendous task. Along with that, he re-established the importance of learning and teaching the ancient Indian scriptures, that is, Shastras, and the ideas of original ancient Vedic religion. For this, he composed work like Rigvedadi Bhashya Bhumika, Satyarth Prakash, and Sanskara Vidhi, and established an institution named Arya Samaj in 1857 with an intention of continuing the social work even in future. This saint, that is ascetic, born in Tankara in Rajkot district in Gujarat, occupies a front position among the spiritual teachers and social reformers of the 19th century. धन्योऽयं भारतदेशो यत्र काले काले देश सेवाये जनहितार्थं च महापुरुषाः जीवनं समर्पयन्ति। एतादृशेषु एकतमः महर्षि दयानन्दः। अस्य महर्षि दयानन्दस्य जन्म सौराष्ट्रदेशे राजकोट जनपदस्य टंकारा नामके ग्रामे अभवत्। तस्य पिता करशन त्रिवेदी, माता च अमृतबेन आसीत्। पिता बाल्यकाले तस्य मूलशंकर इति नामकरणम् अकरोत्। यौवनं प्राप्तस्य मूलशंकरस्य विवाहार्थं तस्य पिता मतिम् अकरोत्, किन्तु पितुः इच्छा तस्मै नारोचत्। सः शाश्वतस्य शिवस्य प्राप्त्यर्थं पितरं गृहं चाल्यजत्। टंकारातः सायलाग्रामः, ततः सिद्धपुरं, ततश्व अवशो चाणोदनगरे नर्मदातटम् अव्रजत्। तत्र गुरुः पूर्णानन्दात् संन्यासदीक्षां गृहीत्वा संन्यासीम् अभवत्। ततः प्रभृति दयानन्द सरस्वती इति तस्य नाम प्रसिद्धम् अगच्छत्। ईश्वर साक्षात्कारस्य तीव्राम् इच्छा मनसि धृत्वा अयं दयानन्दः इस्ततः पर्यटः, परन्तु तस्य इच्छा कथमपि न फलिता। एकदा सः कस्यचित् महानुभावस्य प्रेरणया मथुरायां गुरो विरजानन्दस्य सकाशम् अगच्छत्। विरजानन्दः तं विविधाः विद्याः उपादिशत्। अध्ययनस्य समाप्तो बुद्धाञ्जलिं दयानन्दं गुरुर्वदत्, वत्स, त्वं सुयोग्यः समर्थः च असि। त्वम् इवः गत्वा मानवेषु वेदविद्यां प्रचारय प्रसारय च। तदेव तव जीवनलक्ष्यं भवतु। जनेषु सद्विद्याम् उपदिश्य सत्यं प्रकाशय। सत्यं प्रकाश्य कुरुधि बन्धनानि त्रोटय। अंधश्रद्धया अंधकारं विदारय। एवं जनसेवा कृत्वा कर्मशीलं जीवनं यापय। एवं सस्नेहं प्रबोधितो दयानन्दः ततः निर्गत्य समग्रे भारते विना भेदभावं सर्वान् जनान् वेद धर्मम् उपादिशत्। मूर्तिपूजाम् अस्वीकृत्य अस्पृश्यतां दूरीकर्तुं प्रयत्य जनजागरणाय सदोधम्य समग्रस्य भारतस्य मानव समाजस्य च अविस्मरणीयम् उपकारम् अकरोत्। सद्विधायाः प्रचाराय दयानन्देन बहवः ग्रन्थाः रचिताः। तेषु ऋग्वेदादिभाष्य भूमिका, सत्यार्थ प्रकाश, संस्कार विधिः चेति प्रमुखाः ग्रन्थाः सन्ति। जनसेवाये मुम्बईपुर्यात् एव आर्य समाज नाम्ना एका
संस्था अपि स्थापिता। अस्यां संस्थायां सः किमपि पदं न स्वीकृतवान् परन्तु सामान्य सदस्यताम् एव स्वीकृतवान् सम्प्रति इयं संस्थाम् आर्यजनानां सहयोगेन सञ्चालिता भवति। विना भेदभावं च समाजसेवायाः अनेकान् प्रकल्पान् सञ्चालयति। सम्प्रति सा देशविदेशेषु वटवृक्ष इव वृद्धिं गता वर्तते। महान् तत्त्वज्ञ, प्रखरो वक्ता, जनजीवनस्य परिवर्तक, प्रसिद्ध देशभक्तः अर्वाचीनो महर्षि स्वामी दयानन्दः स्वजीवनं राष्ट्रस्य समुद्राराय समर्पयत्। सदैव लोकहिताय निर्तोयं महर्षि राजस्थान प्रदेशे अजमेर नगरे दीपावल्या तिथो निर्वाणं प्राप्नोत्। नमोस्तु राष्ट्रस्य सुपुत्राय महर्षये दयानन्दाय। नमो महर्षये नित्यं दयानन्दाय धीमते। वेद धर्मो जगत् भूत्ये येन लोके प्रसारितः।